यह भारतीय शिक्षा मंडल गुरुकुल प्रकल्प द्वारा काव्य कल्लोलिन्याः अद्य विंशः कल्लोलः आयोजितो वर्तते। इतोपि अस्माकं सौभाग्यमिदमस्ति यत् अद्य कविरूपेण ये काव्यानि प्रस्तोतुं समाहूताः सन्ति ते महाकवयः सन्ति। एतेषु कविषु केंद्रीय संस्कृत विश्वविद्यालयस्य शैक्षणिक विषय निदेशकाः संस्कृत हिंदी अंग्रेजी ओडियादि भाषासु कवि कर्म दक्षाः बाणभट्ट पंडित राज जगन्नाथ भाऊराव देवरस सेवान्यासादि अनेकैः पुरस्कारैः सभाजिताः बहुविध काव्य प्रणेतारः विजेतारश्च नैकासु स्पर्धासु श्रीमन्तः प्रोफेसर बनमाली बिस्वाल महोदयाः आगताः वर्तन्ते। केंद्रीय संस्कृत विश्वविद्यालय मम पथ प्रदर्शकाः एतेषां गुरुवर्याणां हार्दं स्वागताभिनन्दनं वर्तते काव्य कल्लोलिनी पक्षतः। इदानीम् अहं केंद्रीय संस्कृत विश्वविद्यालय शैक्षणिक विषय निदेशकान् प्रोफेसर बनमाली बिस्वाल महोदयान् सादरम् आकारयामि पद्येन एकी। एतावन्महतोऽस्य विश्वविदुषां विद्यालयस्यादिनं केन्द्रीयस्य शिक्षणविधिं सम्पादयन् सश्रमम्। एतावन्महतोऽस्य विश्वविदुषां विद्यालयस्यादिनं केन्द्रीयस्य समस्तशिक्षणविधिं सम्पादयन् सश्रमम्। छात्रान् व्याकरणं तथा आधुनिकसाहित्यं च सम्पाठयन् आयान्तं वनमालिनं गुरुवरं विश्वासवर्यं भजे विश्वालवर्यं भजे। मान्यः गुरुवः प्रोफेसर बनमाली बिस्वाल महोदयः सादरं प्रार्थयन्ते आशीर्वाद प्रदानाय काव्य पाठाय च। रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। भागरथा विभसंप्रुक्तो भागरथ प्रतिपत्तये जगतः पितरो वंदे पार्वती परमेश्वरो। नमः कविभ्यः नमः सभाभ्यः। भारतीय शिक्षण मंडल गुरुकुल प्रकल्पेन काव्य कल्लोलिन्याः विंश कल्लोलांतर्गतम् समायोजिते अंतर्जालीयेस्मिन् राष्ट्रीये संस्कृत कवि सम्मेलने तत्र भवतां समेषां स्वागतम् अभिनन्दनं च। विशिष्य अस्य कवि सम्मेलनस्य अध्यक्षाः परमादरणीयाः आचार्याः राजाराम शुक्ल महोदयाः संपूर्णानंद संस्कृत विश्वविद्यालयस्य कुलपतिचराः काव्य कल्लोलिन्याः कविगोष्ठ्याः प्रवर्तकाः आचार्यः रामचंद्र भट्ट महोदयाः संयोजकाः
डॉक्टर श्रीनाथ धर द्विवेदी महोदयः केंद्रीय संस्कृत विश्वविद्यालयस्य गरली परिसरे व्याकरण विभागाचार्यः आमंत्रित सहकविषु अन्यतमः डॉक्टर प्रोफेसर कमलाकांत त्रिपाठी महोदयः संपूर्णानंद संस्कृत विश्वविद्यालयस्य मीमांस विभागीय आचार्यः युवा कवयः वैयाकरण मधुसूदन मिश्र महोदयः कवयित्र्यः विदुष्यः डॉक्टर आभाजा महोदयः मंगलाचरणकर्तारः डॉक्टर विजय कुमार शर्मा महोदयः तथा अनुप्रणाल्या संयुक्ताः सर्वे काव्यरसिकाः सहृदयः एतत् राष्ट्रीयं संस्कृत कविसम्मेलनमस्ति अतः आदौ तावत् राष्ट्रकवेः कविकुलगुरोः कालिदासस्य वन्दनात्मकं सुरचितं मङ्गलाचरणपञ्चकं प्रस्तौमि कविकुलगुरुं नौमि कालिदासं महाकविं सरसरससंवेद्यं रससिद्धं कवीश्वरं विश्वकवीं च तं वन्दे यस्य दृष्टिश्च वैश्विकी विश्वकवीं च तं वन्दे यस्य दृष्टिश्च वैश्विकी ध्वनितं यस्य काव्येषु ध्वनितं यस्य काव्येषु वसुधैककुटुम्बकं कवीं भारतीयं वन्दे कालिदासं महाकवीं वन्दे भारतेजस्य निःश्वसिति च जीवितं राजवंशावलीजेन रघुवंशे च वर्णिता कुमारसंभवे प्रोक्ता विशिष्टा जनजातयः एवं मेघदूते काव्ये मेघमार्गचलेन वै पूर्ण भारतवर्षस्य कृतम् अपूर्ववचित्रणम् पूर्णभारतवर्षस्य कृतम् अपूर्वचित्रणम् अत्र अध्यक्षप्रमुखाः नैके वाराणसीयाः आचार्याः विराजन्ते अतः काशीं काशीविश्वनाथं च अधिकृत्य कानिचन पद्यानि श्रावयामि काश्यां प्रत्ननगर्यां तु गङ्गायाः पश्चिमे तटे साक्षाच्च हृदये काश्यः ज्योतिर्लिङ्गं प्रतिष्ठितम् पशी वरुणयोर्जत्र नद्योश्च सङ्गमे मतः नगरी विश्वनाथस्य वाराणसी प्रसिद्ध्यति त्रिलोकेस्ति विशिष्टेयं काशी मुख्यप्रदायिनी यत्र मरणमात्रेण पुनर्जन्म न विद्यते प्राचीना नगरी शंभो त्रिशूलो परिराजते प्राचीना नगरी शंभो त्रिशूलो परिराजते संस्कृतेः राजधानीयं भारतस्य सुसम्मता युगयुगान्तरादेतत् पीठमत्र विराजते त्रिशूले प्रलये श्वेतत् मन्दिरं हि सुरक्षितम् भक्ताश्चात्र समायान्ति देशादस्मान् न केवलं विश्वस्य नैकदेशेभ्यः श्रद्धालवः समागताः काश्यां वै विश्वनाथस्य दर्शनस्य फलं महत् तत्त्वज्ञानेन निर्वाणोऽप्यत्र भवितुमर्हति तत्त्वज्ञानेन निर्वाणोऽप्यत्र भवितुमर्हति इतः पूर्वम् अहं देवप्रयागे 6 वर्षाणि उषितवान् देवभूमिष्ठो देवप्रयागः 5 प्रयागेषु प्रथमः प्रयागः तत्र भागीरथी अलकनन्दयोः अपूर्वः सङ्गमः वर्तते तथैव गङ्गा सो नाम्ना आविर्भवति गङ्गायाः नाम तथैव आयाति लोकपरम्परायां भागीरथी श्वश्रुः अलकनन्दा च वधू मन्यते तां भावभूमिम् आश्रित्य कानिचन पद्यानि श्वश्रुवध्वश्च सम्बन्धः विशिष्टः परिकल्प्यते विरोधोऽपि तयोर्लोके नादिकालात् प्रवर्तते अनादिकालात् विरोधोऽपि तयोर्लोके नादिकालात् प्रवर्तते
अपवादा भवन्त्येव सर्वत्र नैव संसितिः तयोर वैमत्य वार्ता तु सर्वत्र दरीदृश्यते तयोर वैमत्य वार्ता तु सर्वत्र दरीदृश्यते किन्तु देव प्रयागे च वार्ता भिन्नैव दृश्यते श्वश्रुआ समन्वयो बद्ध्वाः देव प्रयाग संगमे वधू रलकनन्दास्ति श्वश्रुर भागीरथी मता श्वश्रुआस्तत्र महत्त्वं च सर्वथा परिलक्षितम् तत्र श्वश्रुआश्च धारायां बद्ध्वा धारा विलीयते भागीरथ्याश्च धारा तु बहत्यपरिवर्तिता लोकेपि यत्र जीतीयं भवत्यद्यापि पालिता गृहं स्वर्गायितं तत्र गृहगताश्च देवताः आधुनिके युगे किञ्चित् वैपरीत्यं समागतं चालयति वधुरद्य नूतनां स्वपरम्परां सामाजिक्यां व्यवस्थायां यत्रेदृशी विसङ्गतिः नरकायितं गृहं तत्र क्वचित् भवितुमर्हति श्वश्रुबद्ध्वश्च वैमत्यात् क्वचित् बन्या भयङ्करी वहति पावनी गङ्गा श्वश्रुबद्ध्वोः समन्वयात् श्वश्रुबद्ध्वश्च वैमत्यात् क्वचित् बन्या भयङ्करी बन्या सदृशी भयङ्करी स्थितिः भवति यदि वैमत्यं वर्तते श्वश्रुबद्ध्वोः मध्ये श्वश्रुबद्ध्वश्च वैमत्यात् क्वचित् बन्या भयङ्करी वहति पावनी गङ्गा श्वश्रुबद्ध्वः समन्वयात् यत्र श्वश्रुबद्ध्वोः समन्वयः वर्तते ततः गङ्गा प्रारभते गङ्गा प्रवहति भवति पावनी गङ्गा श्वश्रुबद्ध्वः समन्वयात् संगमात् देवनद्योश्च गङ्गोत्पत्तिः प्रसिद्ध्यति लोकम् उपदिशत्यत्र श्वश्रुबद्ध्वश्च कल्पना एवं कथ्यते कल्पना मया कृता एवमेव तत्रैव देवप्रयागे संगमे देवो रघुनाथो विराजते तस्यैव वंदनं क्रियते पंच पद्यपंचकेन भागीरथी नदी बाते भागीरथी नदी बाते यस्य प्रफुल्लितं वपुः भागीरथी नदी बातेर यस्य प्रफुल्लितं वपुः कस्यचित् माइक आन् अस्ति तर्हि गामयामि कृपया म्यूट् कुर्वन्तु यत्र कुत्रापि भागीरथी नदी बातेर यस्य प्रफुल्लितं वपुः तस्मै राजीव निद्राय नमोस्तु राघवाय नमः बातेरलकनन्दायाः यस्य हर्षायितं मनः नमोस्तु योगवन्द्याय नमोस्तु जोगिवन्द्याय तस्मै श्री परमात्मने दुराद्देवप्रयागाश्च मन्दिरं यस्य राजते सीता लक्ष्मणहीनाय नमोस्तु चैकमृत्तये अत्र रामः रामस्य एकला मूर्ति तत्र पूज्यते तत्र सीता लक्ष्मणयोः मूर्तिः तत्र नास्ति अदेव दुराद्देवप्रयागाश्च मन्दिरं यस्य राजते सीतालक्ष्मणहीनाय नमोस्तु चैकमृतये रमधातोश्च निष्पर्णो रामशब्दोऽस्ति सार्थकः रमन्ते योगिनो यस्मिन् तस्मै रामाय धीमहि अत्र बहवः वैयाकरणाः सन्ति अदेव पद्यद्वये मया सप्तविभक्तिनां प्रयोगं कृत्वा रामस्य वन्दनं कृतं यथा प्रसिद्धं पद्यं वर्तते रामो राजमणि सदा विजयते तस्यामेव धारायां मया पद्यद्वयेन तत्र सप्तविभक्तिनां प्रयोगः कृतः रामो राजमणेर्बन्ध्यो रामं वन्दामहे वयं रक्षिताश्चैव रामेण रामाय च नमोऽस्तु नः त्राता नास्त्यत्र रामाच्च वयं रामस्य सेवकाः चित्तलयो भवेद् रामे हे राम त्रायिणः सदा तस्यामेव भावधारायां केवलं भिन्नशैल्या पद्यद्वयं मया प्रस्तुतं गते त्रयोदशदिने विश्वपुस्तकदिवसः आसीत्
मया कानिचन पद्यानि विलिख्य मुखपुस्तके प्रसारितवान् प्रसारितानि पद्यानि तान्यत्र श्रावयामि। दिनांके च त्रयोविंशे चांगले मासे प्रिले पुनः पुस्तक दिवसो विश्वे सर्वत्र परिपाल्यते। मानवानां च सन्मित्रं सदा भवति पुस्तकं मातुः परं गुरुस्थानं पुस्तकमेव मन्यते। पुस्तकम् इतिहासस्य दर्पणमेव वर्तते। पुस्तकमेव लोकेस्मिन् भविष्य मार्गदर्शकम्। पुस्तकस्था च सा विद्या मस्तकस्था यदा भवेत् कार्यकाले समत्वर्णे फलप्रदा भवेत् पुनः। जी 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 अंतर्जाल युगे किन्तु वैपरीत्यं च दृश्यते। विहाय पुस्तकं छात्राः पठन्ति मुखपुस्तकम्। जी जी गुरुजी पुस्तक पठने चाद्य सर्वेषां क्षियते रुचिः। अंतर्जाल पटलेद्य सर्वे सन्त्येव जीविताः। दिवसस्याद्य महत्त्वम् अभिवर्धते। पुस्तक दिवसस्याद्य महत्त्वम् अभिवर्धते। पुस्तकस्य जलस्थानं गृह्णाति मुखपुस्तकम्। अद्य पुस्तकस्य स्थानं मुखपुस्तकं गृह्णाति इति अतैव पुस्तक दिवसस्य अधिकं महत्त्वं वर्तते इति मया तत्र प्रतिपादितम्। अस्तु काकोपि हंसायते इति काचन समस्या पृथ्वी संयोजकेन द्विवेदी महोदयेन उद्घोषिता आसीत्। समयाभावात् लेखितुं न शक्तवान्। सद्य एव पद्यद्वयं मया विरचितं तत् श्रावयितुम् इच्छामि। स्वागतं भवतां। अग्रे पुनः कानिचन पद्यानि पूरयित्वा प्रेषयामि यदि अवसरः अस्ति तर्हि भवन्तः द्रष्टुं शक्नोति। पूर्णे अत्र काकोऽपि हंसायते। पूर्णे स्वार्थमये युगेद्य विकटे सत्यं पराभूयते। प्रभावोद्य समग्र विश्वफलके मिथ्याश्रुतो दृश्यते। अल्पज्ञोद्य स्वचाटुकार वचनैः विज्ञो विवेकी मतः दुर्नीति कवचैर् विभूषित बपुः काकोद्य हंसायते। दुर्नीति कवचैर् विभूषित बपुः काकोद्य हंसायते। काकोऽपि हंसायते। काकः अद्य हंसायते। काकोद्य हंसायते शक्यते। या शिक्षा क्षमते न वै गणयितुं भेदं सतः असतः भेदं गणयितुं न क्षमते। या शिक्षा क्षमते न वै गणयितुं भेदं सतश्चासतः तां शिक्षां कथयन्ति चेत् खलु जनाः दौर्भाग्यमेतन्महत्। या शिक्षात्र जनाश्च नोपदिशति त्यक्तुम् असत्यान् पथः सा शिक्षा यदि सेव्यतेऽत्र जगति काकोऽपि हंसायते। एवमेव पद्यं लिखितम्। अग्रे किञ्चित् लिखिष्यामि एतद् विषये। अस्तु, मया तु समयः मन्ये गृहीतः, यावत्कालः अपेक्ष्यते। अतैव अत्रैव सर्वेभ्यः धन्यवादान् वितीर्य विरमामि। धन्यवादः। अपूर्वं कापि तथापि हृदयं हरति तत्काव्यं। मान्याः